अश्वते प्रयतो भूत्वा जुहुयादाज्ञमन्वहम् श्रियः पञ्चदशग्रञ्च श्रीकामस्य तदञ्जपेत् आनन्दः कद्धमश्चैव निक्लीतैति विसुराः ऋषयश्चेत्रयः पुत्राः स्वयं श्रीदेवी देवता पद्माविने पद्मभूरो पद्माक्षी पद्मसम्भवे मम्माभयस्व पद्माक्षे सौख्यं लभाम्यहम् अश्वदाय जगोदाय धनदाय महातले धनं मे युजतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अस्य स्वाजाभिगोरधम् प्रजानां भवसि माता आयुष्मन्तं करोतु माम् अग्निर्वसतिर्भव आदित्यायुवतेजो भव विष्णुरिव श्रीमान् भव ब्रह्मायुरायुर्भव आयुरायुर्भव धान्यं धनं पशुं बहुपुत्रलाभं सततं वचनं दीर्घायुः। మరిన్ని ట్రెండింగ్ వీడియోల కోసం న్యూస్ 18 తెలుగు యూట్యూబ్ ఛానల్ ను సబ్స్క్రైబ్ చేసుకోండి।